नमो भगवत्यै आर्यप्रज्ञापारमितायै आर्यवलोकितेश्वरो बोधिसत्वो गम्भीराय प्रज्ञापारमिताय चर्यां चर्माणो व्यवलोकयति स्म पञ्चस्कन्धाः तांश्च स्वभावशून्यान् पश्यति स्म। इह सारिपुत्ररूपं शून्यतेव रूपं रूपान्न पृथक् शून्यतायान पृथक् रूपम् यद्रूपं सा शून्यता या शून्यता तद्रूपम् एवमेव वेदना संज्ञा संस्कार विज्ञानानि इह सारिपुत्र सर्वधर्मः शून्यता लक्षणा अनुत्पन्ना अनिरुद्धा अमला न विमला नो नान परिपूर्णः तस्मादच्छारिपुत्र शून्यतायां न रूपं न वेदना न संज्ञा न संस्कारा न विज्ञानानि न चक्षुः श्रोत्रघ्राण जीव कायमनांसि न रूप शब्द गन्धरस स्पृष्टव्यधर्मः न चक्षुर्धातुर्यावन्न मनोविज्ञानधातुः न विद्या न विद्याक्षयो यावन्न जरामरणं न जरामरणाक्षयो न दुःखसमुदय निरोधमार्ग न ज्ञानं न प्राप्तिः तस्माद् प्राप्तित्वाद् बोधिसत्त्वानां प्रज्ञापारमितामाश्रित्य विहरत्य चित्तवर्णास्तित्वादत्रस्तो विपर्यासातिक्रान्तो निष्ठनिर्वाणः त्रियद्व्यवस्थितः सर्वबुद्धः प्रज्ञापारमितामाश्रित्यानुत्तारं सम्यक्षं बोधिम् अभिसम्बुद्धः तस्माच्ज्ञातव्यं प्रज्ञापारमिता महामन्त्रो महाविद्यामन्त्रो
अनुत्तरमन्त्रो असमसमन्त्रः सर्वदुःखप्रशमनः सत्यम् अमिथ्यात्वात् प्रज्ञापारमितायामुक्तो मन्त्रः तद्यथा गते गते पारगते पारसंगते बोधिस्वः गते गते पारगते पारसंगते बोधिस्वः। इति प्रज्ञापारमिताहृदयं समाप्तम्। नमो भगवत्यै आर्यप्रज्ञापारमितायै आर्यवलोकितेश्वरो बोधिसत्वो गम्भीराय प्रज्ञापारमिताया चर्यां चर्माणो व्यवलोकयति स्म पञ्चस्कन्धाः तांश्च स्वभावशून्यान् पश्यति स्म। इह सारिपुत्ररूपं शून्यताम् शून्यतेव रूपम् रूपान्न पृथक् शून्यता शून्यतायान पृथक् रूपम् यद्रूपं सा शून्यता या शून्यता तद्रूपम् एवमेव वेदना संज्ञा संस्कार विज्ञानानि इह सारिपुत्र सर्वधर्मः शून्यता लक्षणा अनुत्पन्ना अनिरुद्धा अमला न विमला नो नान परिपूर्णः तस्मादच्छारिपुत्र शून्यतायां न रूपं न वेदना न संज्ञा न संस्कारा न विज्ञानानि न चक्षुः श्रोत्रघ्राणजीव कायमनांसि
न रूपशब्दगन्धरस स्प्रष्टव्यधर्मः न चक्षुर्धातुर्यावन्न मनोविज्ञानधातुः न विद्या न विद्याक्षयो यावन्न जरामरणं न जरामरणाक्षयो न दुःखसमुदयनिरोधमार्ग न ज्ञानं न प्राप्तिः तस्माद् प्राप्तित्वाद् बोधिसत्त्वानां प्रज्ञापारमितामाश्रित्य विहरत्यचित्तवर्णा चित्तवर्णास्तित्वादत्रस्तो विपर्यासातिक्रान्तो निष्ठनिर्वाणः त्रियत्वव्यवस्थितः सर्वबुद्धः प्रज्ञापारमितामाश्रित्यानुत्तारम् सम्यक्षं बोधिम् अभिसम्बुद्धः तस्माच्ज्ञातव्यम् प्रज्ञापारमिता महामन्त्रो महाविद्यामन्त्रो अनुत्तरमन्त्रो असमसमन्त्रः सर्वदुःखप्रशमनः सत्यम् अमिथ्यात्वात् प्रज्ञापारमिताया मुक्तो मन्त्रः तद्यथा गते गते पारगते पारसंगते बोधि स्वः गते गते पारगते पारसंगते बोधि स्वः इति प्रज्ञापारमिताहृदयं समाप्तम्। नमो भगवत्यै आर्यप्रज्ञापारमितायै आर्यवलोकितेश्वरो बोधिसत्त्वो गम्भीराया प्रज्ञापारमिताया चर्यां चर्माणो व्यवलोकयति स्म पञ्चस्कन्धाः तां च स्वभावशून्यान्
पश्यति स्म। इह सारिपुत्ररूपं शून्यता शून्यतेव रूपम् रूपान्न पृथक् शून्यता शून्यतायान पृथक् रूपम् यद्रूपं सा शून्यता या शून्यता तद्रूपम्। एवमेव वेदना संज्ञा संस्कार विज्ञानानि इह सारिपुत्र सर्वधर्मः शून्यता लक्षणा अनुत्पन्ना अनिरुद्धा अमला न विमला नोनान परिपूर्णः। तस्माद् छारिपुत्र शून्यतायां न रूपं न वेदना न संज्ञा न संस्कारा न विज्ञानानि न चक्षुः श्रोत्रघ्राणजीव कायमनांसि न रूपशब्दगन्धरस स्पृष्टव्यधर्मः। न चक्षुर्धातुर्यावन्न मनोविज्ञानधातुः न विद्या नाविद्या न विद्याक्षयो नाविद्याक्षयो यावन्न जरामरणं न जरामरणाक्षयो न दुःखसमुदयनिरोधमार्ग न ज्ञानं न प्राप्तिः। तस्माद् प्राप्तित्वाद् बोधिसत्त्वानां प्रज्ञापारमितामाश्रित्य विहरत्य चित्तवर्णा चित्तवर्णास्तित्वाद् त्रस्तो विपर्यासातिक्रान्तो निष्ठनिर्वाणः त्रियद्व्यवस्थितः सर्वबुद्धः। प्रज्ञापारमितामाश्रित्यानुत्तारं सम्यक्षं बोधिम् अभिसम्बुद्धः। तस्माच्ज्ञातव्यम् प्रज्ञापारमिता महामन्त्रो महाविद्यामन्त्रो अनुत्तरमन्त्रो असमसमन्त्रः सर्वदुःखप्रशमनः सत्यम् अमिथ्यात्वात् प्रज्ञापारमिताया मुक्तो मन्त्रः तद्यथा गते गते पारगते पारसंगते बोधिस्वः गते गते पारगते पारसंगते बोधिस्वः।
इति प्रज्ञापारमिताहृदयं समाप्तम्। नमो भगवत्यै आर्यप्रज्ञापारमितायै आर्यवलोकितेश्वरो बोधिसत्त्वो गम्भीराया प्रज्ञापारमिताया चर्यां चर्माणो व्यवलोकयति स्म पञ्चस्कन्धाः तांश्च स्वभावशून्यान् पश्यति स्म। इह सारिपुत्ररूपं शून्यतां शून्यतेव रूपं रूपान्न पृथक् शून्यता शून्यतायान पृथक् रूपम् यद्रूपं सा शून्यता या शून्यता तद्रूपम् एवमेव वेदना संज्ञा संस्कार विज्ञानानि इह सारिपुत्र सर्वधर्मः शून्यता लक्षणा अनुत्पन्ना अनिरुद्धा अमला न विमला नो नान परिपूर्णः तस्मादच्छारिपुत्र शून्यतायां न रूपं न वेदना न संज्ञा न संस्कारा न विज्ञानानि न चक्षुः श्रोत्रघ्राणजीव कायमनांसि न रूपशब्दगन्धरस स्पृष्टव्यधर्मः न चक्षुर्धातुर्यावन्न मनोविज्ञानधातुः न विद्या नाविद्या न विद्याक्षयो नाविद्याक्षयो यावन्न जरामरणं न जरामरणाक्षयो न दुःखसमुदयनिरोधमार्ग न ज्ञानं न प्राप्तिः तस्माद् प्राप्तित्वाद् बोधिसत्त्वानां प्रज्ञापारमितामाश्रित्य
विहरत्य चित्तवर्णा चित्तवर्णास्तित्वादत्रस्तो विपर्यासातिक्रान्तो निष्ठनिर्वाणः त्रियत्वव्यवस्थितः सर्वबुद्धः प्रज्ञापारमितामाश्रित्यानुत्तारम् सम्यक्षं बोधिम् अभिसम्बुद्धः तस्माच्ज्ञातव्यम् प्रज्ञापारमिता महामन्त्रो महाविद्यामन्त्रो अनुत्तरमन्त्रो असमसमन्त्रः सर्वदुःखप्रशमनः सत्यम् अमिथ्यात्वात् प्रज्ञापारमिताया मुक्तो मन्त्रः तद्यथा गते गते पारगते पारसंगते बोधि स्वः गते गते पारगते पारसंगते बोधि स्वः इति प्रज्ञापारमिताहृदयम् समाप्तम्। नमो भगवत्यै आर्यप्रज्ञापारमितायै आर्यवलोकितेश्वरो बोधिसत्त्वो गम्भीराया प्रज्ञापारमिताया चर्यां चर्माणो व्यवलोकयति स्म पञ्चस्कन्धाः तांश्च स्वभावशून्यान् पश्यति स्म। इह सारिपुत्ररूपं शून्यतेव रूपं रूपान्न पृथक् शून्यतायान पृथक् रूपम् यद्रूपं सा शून्यता या शून्यता तद्रूपम् एवमेव वेदना संज्ञा संस्कार विज्ञानानि
इह सारिपुत्र सर्वधर्मः शून्यता लक्षणा अनुत्पन्ना अनिरुद्धा अमला न विमला नो नान परिपूर्णः तस्मादच्छारिपुत्र शून्यतायां न रूपं न वेदना न संज्ञा न संस्कारा न विज्ञानानि न चक्षुः श्रोत्रघ्राणजीव कायमनांसि न रूपशब्दगन्धरस स्पृष्टव्यधर्मः न चक्षुर्धातुर्यावन्न मनोविज्ञानधातुः न विद्या न विद्याक्षयो यावन्न जरामरणं न जरामरणाक्षयो न दुःखसमुदयनिरोधमार्ग न ज्ञानं न प्राप्तिः तस्माद् प्राप्तित्वाद् बोधिसत्त्वानां प्रज्ञापारमितामाश्रित्य विहरत्यचित्तवर्णा चित्तवर्णास्तित्वादत्रस्तो विपर्यासातिक्रान्तो निष्ठनिर्वाणः त्रियद्व्यवस्थितः सर्वबुद्धः प्रज्ञापारमितामाश्रित्यानुत्तारं सम्यक्षं बोधिम् अभिसम्बुद्धः तस्माच्ज्ञातव्यं प्रज्ञापारमिता महामन्त्रो महाविद्यामन्त्रो अनुत्तरमन्त्रो असमसमन्त्रः सर्वदुःखप्रशमनः सत्यम् अमिथ्यात्वात् प्रज्ञापारमिताया मुक्तो मन्त्रः तद्यथा गते गते पारगते पारसंगते बोधिस्वः गते गते पारगते पारसंगते बोधिस्वः इति प्रज्ञापारमिताहृदयं समाप्तम्। नमो भगवत्यै
प्रज्ञापारमितायै आर्यवलोकितेश्वरो बोधिसत्वो गम्भीराया प्रज्ञापारमिताया चरयां चरमाणो व्यवलोकयति स्म पञ्चस्कन्धाः तां च स्वभावशून्यान् पश्यति स्म। इह सारिपुत्ररूपं शून्यताम् शून्यतेव रूपम् रूपान्न पृथक् शून्यता शून्यतायान पृथक् रूपम् यद्रूपं सा शून्यता या शून्यता तद्रूपम् एवमेव वेदना संज्ञा संस्कार विज्ञानानि इह सारिपुत्र सर्वधर्मः शून्यता लक्षणा अनुत्पन्ना अनिरुद्धा अमला न विमला नो नान परिपूर्णः तस्मादच्छारिपुत्र शून्यतायां न रूपं न वेदना न संज्ञा न संस्कारा न विज्ञानानि न चक्षुः श्रोत्रघ्राणजीव कायमनांसि न रूपशब्दगन्धरस स्पृष्टव्यधर्मः न चक्षुर्धातुर्यावन्न मनोविज्ञानधातुः न विद्या न विद्याक्षयो यावन्न जरामरणं न जरामरणाक्षयो न दुःखसमुदयनिरोधमार्ग न ज्ञानं न प्राप्तिः तस्माद् प्राप्तित्वाद् बोधिसत्त्वानां प्रज्ञापारमितामाश्रित्य विहरत्य चित्तवर्णास्तित्वादत्रस्तो विपर्यासातिक्रान्तो निष्ठनिर्वाणः त्रियत्वव्यवस्थितः सर्वबुद्धः प्रज्ञापारमितामाश्रित्यानुत्तारम् सम्यक्षं बोधिम् अभिसम्बुद्धः तस्माच्ज्ञातव्यम् प्रज्ञापारमिता महामन्त्रो महाविद्यामन्त्रो अनुत्तरमन्त्रो असमसमन्त्रः सर्वदुःखप्रशमनः
सत्यम् अमिथ्यात्वात् प्रज्ञापारमितायामुक्तो मन्त्रः तद्यथा गते गते पारगते पारसंगते बोधिस्वः गते गते पारगते पारसंगते बोधिस्वः इति प्रज्ञापारमिताहृदयं समाप्तम्। नमो भगवत्यै आर्यप्रज्ञापारमितायै आर्यवलोकितेश्वरो बोधिसत्त्वो गम्भीराया प्रज्ञापारमिताया चर्यां चर्माणो व्यवलोकयति स्म पञ्चस्कन्धाः तांश्च स्वभावशून्यान् पश्यति स्म। इह सारिपुत्ररूपं शून्यतां शून्यतेव रूपं रूपान्न पृथक् शून्यता शून्यतायान पृथक् रूपम् यद्रूपं सा शून्यता या शून्यता तद्रूपम् एवमेव वेदना संज्ञा संस्कार विज्ञानानि इह सारिपुत्र सर्वधर्मः शून्यता लक्षणा अनुत्पन्ना अनिरुद्धा अमला न विमला नो नान परिपूर्णः तस्मादच्छारिपुत्र शून्यतायां न रूपं न वेदना न संज्ञा न संस्कारा न विज्ञानानि न चक्षुः श्रोत्रघ्राणजीव कायमनांसि न रूपशब्दगन्धरस स्पृष्टव्यधर्मः।
न चक्षुर्धातुर्यावन्न मनोविज्ञानधातुः न विद्या नाविद्या न विद्याक्षयो नाविद्याक्षयो यावन्न जरामरणं न जरामरणाक्षयो न दुःखसमुदयनिरोधमार्ग न ज्ञानं न प्राप्तिः तस्माद् प्राप्तित्वाद् बोधिसत्त्वानां प्रज्ञापारमितामाश्रित्य विहरत्यचित्तवर्णा चित्तवर्णास्तित्वादत्रस्तो विपर्यासातिक्रान्तो निष्ठनिर्वाणः त्रियत्वव्यवस्थितः सर्वबुद्धः प्रज्ञापारमितामाश्रित्यानुत्तारम् सम्यक् बोधिम् अभिसम्बुद्धः तस्माच्ज्ञातव्यम् प्रज्ञापारमिता महामन्त्रो महाविद्यामन्त्रो अनुत्तरमन्त्रो असमसमन्त्रः सर्वदुःखप्रशमनः सत्यम् अमिथ्यात्वात् प्रज्ञापारमिताया मुक्तो मन्त्रः तद्यथा गते गते पारगते पारसंगते बोधि स्वः गते गते पारगते पारसंगते बोधि स्वः इति प्रज्ञापारमिता हृदयं समाप्तम्।